विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महान्तं विभान्तं गुहान्तं गुणान्तं सुखान्तं स्वयं धाम रामं प्रपद्ये। शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महेशं प्रपद्ये। यदा वर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति कास्यं तदेकं परं तारकब्रह्मरूपं भजेऽहं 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 भजेऽहम्। महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशं सदा जानकी लक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेऽहं भजेऽहम्। क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नदच्चञ्चरीमञ्जरीलोलमालम् लसच्चन्द्रिका स्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटिरत्नस्फुरत्कान्तिनीराजनाराधिताङ्घ्रिम् पुरः प्राञ्जलीनाञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेऽहं भजेऽहं सदा रामचन्द्रं त्वदन्मन्यमन्येन मन्येन मन्ये। यदा मत्समीपं कृतान्तत्समेत्य प्रचण्ड प्रकोपैर्भटैर्भीषयेन्मान् तदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणासं सकोदण्डबाणम्। निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौमित्रिणा कैकयी नन्दनेन स्वशक्त्यानुभक्त्या च संसेव्यमाना। स्वभक्ताग्रगण्यैः कपीशैर्महिषैरनीकैरनेकैश्च राम प्रसीद नमस्ते नमस्त्वीश राम प्रसीद प्रसाधि प्रसाधि प्रकाशं प्रभो मां। त्वमेवासि दैवं परं मे यदेकं सुचैतन्यमेतत्त्वदन्यं न मन्ये यतो भूदमेयं वियद्वायुतेजो जलोर्व्याधिकार्यं चरञ्चाचरं च। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकी जीवितेशाय तुभ्यं नमः पुण्डरीकाय ताक्षाय तुभ्यं नमो भक्तियुक्तानुरक्ताय तुभ्यं नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय। नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्व। विश्वपित्रे नमो विश्वमात्रे। नमस्ते नमस्ते समस्त प्रपञ्च प्रभोग प्रयोग प्रमाण प्रवीण मदीयं मनस्त्वत्पदद्वन्द्वसेवा विधातुं प्रवृत्तं सुचैतन्यसिद्ध्यैः। शिलापि त्वदङ्घ्रिक्षमासङ्गिरेणो प्रसादाद्धि चैतन्यमाधत्त राम नरस्त्वत्पदद्वन्द्वसेवा विधानात् सुचैतन्यमेतीति किञ्चित्रमत्र। पवित्रं चरित्रं विचित्रं त्वदीयं नरायै स्मरन् त्वन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोऽन्ते। स पुण्यः स गण्यः शरण्यो ममायं नरो देवयो देवचूडामणिं त्वं सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम। प्रचण्ड प्रताप प्रभाभा विभूत प्रभोतारि प्रभो रामचन्द्र बलन्ते कथं वर्ण्यतेतीव बाल्ये यतो खण्डिचण्डीशको दण्डदण्डम्। दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्गमध्यस्थरक्षो गणेशं भवन्तं विना रामवीरो नरो वा सुरो वा मरो वा जयेत्कस्त्रिलोक्याम्। सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तम्। असीता समेतैरकोदण्डभूषैरसौमित्रिवन्द्यैरचण्डप्रतापैः रलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलन्दैवतैर्नः। अवीरासनस्थैरचिन्मुद्रिकाढ्यैरभक्ताञ्जनेयादितत्त्वप्रकाशै रमन्दारमूलैरमन्दारमालैररामाभिधेयैरलन्दैवतैर्नः। असिन्धुप्रकोपैरवन्द्यप्रतापैरबन्धुप्रयाणैरमन्दस्मिताढ्यै रदण्डप्रवासैरखण्डप्रबोधैररामाभिधेयैरलन्दैवतैर्नः। हरे राम सीतापते रावणारे खरारे मुरारे सुरारे वरेति लपन्तं नयन्तं सदा कालमेवं समालोकयालोकयाशेषबन्धो। नमस्ते सुमित्रा सुपुत्राभिवन्द्य नमस्ते सदा कैकयी नन्दनेड्य नमस्ते सदा वानराधीश वन्द्य नमस्ते नमस्ते सदा रामचन्द्र। प्रसीद प्रसीद प्रचण्ड प्रताप प्रसीद प्रसीद प्रचण्डारिकाल प्रसीद प्रसीद प्रपन्नानुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र। निजे मान। मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र। सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्तं सनमन्तं सुदन्तं हसन्तं हनुमन्तमन्तर्भजेतं नितान्तम्। राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दं पिबन्नन्वहं नन्वहं नैव मृत्योर्बिभेदि प्रसादादसादत्तवैव। असीता समेतैरकोदण्डभूषैरसौमित्रिवन्द्यैरचण्डप्रतापैरलङ्केशकालैरसुग्रीवमित्रैररामाभिधेयैरलन्दैवतैर्नः।